ॐ श्रीकृष्णस्तोत्रम् इन्द्र उवाच अक्षरं परमं ब्रह्म ज्योतिरूपं सनातनं गुणातीतं निराकारं स्वेच्छामयमनन्तकं भक्तध्यानाय सेवायै नानारूपधरं वरं शुक्लरक्तपीतश्यामं युगानुक्रमेण च शुक्लतेजः स्वरूपं च सत्यस्वरूपिणीं त्रेतायां कुङ्कुमाकारं ज्वलन्तं ब्रह्मतेजसा द्वापरे पीतवर्णं च शोभितं पीतवाससा कृष्णवर्णं कलौ कृष्णं परिपूर्णतमं प्रभुं नवधाराधरोत्कृष्ट श्यामसुन्दरविग्रहं नन्दैकनन्दनं वन्दे यशोदानन्दनं प्रभुं गोपिकाचेतनहरं राधा प्राणाधिकं परं विनोदमुरलीशब्दं कुर्वन्तं कौतुकेन च रूपेणा प्रतिमेनैव रत्नभूषणभूषितं कन्दर्पकोटिसौन्दर्यं बिभ्रतं शान्तमीश्वरं क्रीडन्तं राधया सार्धं बृन्दारण्ये च कुत्रचिन्निर्जनेरण्ये राधावक्षस्थितं जलक्रीडां प्रकुर्वन्तं राधया सह कुत्रचित् राधिका कावरीभारं कुर्वन्तं कुत्रचिद्वने कुत्रचिद्राधिकापादे दन्तवन्तमलन्तकं सदा चर्चिताम्बूलं गृह्णन्तं कुत्रचिन्मुदा पश्यन्तं कुत्रचिदाचिद्राधां पश्यन्ति वक्रचक्षुषा दन्तवन्तं च राधायै कृत्वा मालां च कुत्रचिद्राधया सार्धं गच्छन्तं रासमण्डलं राधा दत्तां गले मालां धृतवन्तं च कुत्रचित् सार्धं गोपालिकाभिश्च विहरन्तं च कुत्रचित् राधां गृहीत्वा गच्छन्तं विहायतां च कुत्रचित् विप्रपत्नी दत्तमन्नं भुक्तवन्तं च कुत्रचित् भुक्तवन्तं तालफलं बालकैः सह कुत्रचित् वस्त्रं गोपालिकानां च हरन्तं कुत्रचिन्मुदा गवां गणं व्याहरन्तं कुत्रचिद्बालकैः सह कालीमयमूर्ध्निं पादाब्जं दन्तवन्तं च कुत्रचित् विनोदमुरलीशब्दं कुर्वन्तं कुत्रचिन्मुदा गायन्तं रम्यसङ्गीतं कुत्रचिद्बालकैः सह स्तुत्वा शक्रस्तवेन्द्रेण प्रणनाम हरिं भिया पुरा दत्तेन गुरूणां रणे वृत्रासुरेण च कृष्णेन दत्तं कृपया ब्रह्मणे च तपस्यते एकादशाक्षरो मन्त्रः कवचं सर्वलक्षणं दत्तमेतत्त्वकुमाराय पुष्करे ब्रह्मणा पुरा कुमारोऽङ्गिरसे दत्तं गुरुवे गिरसा मुने इदमिन्द्रकृतं स्तोत्रं नित्यं भक्त्या च यः पठेत् स हि प्राप्य दृढां भक्तिमन्ते दास्यं लभेत् ध्रुवं जन्म मृत्युजरा व्याधि शोकेभ्यो मुच्यते नरः न हि पश्यति स्वप्नेऽपि यमदूतं यमालयम् इति श्री ब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे कृष्णस्तोत्रम् इन्द्रकृतं सम्पूर्णम्। ॐ श्रीकृष्णस्तोत्रम् इन्द्र उवाच अक्षरं परमं ब्रह्म ज्योतिरूपं सनातनं गुणातीतं निराकारं स्वेच्छामयमनन्तकं भक्तध्यानाय सेवायै नानारूपधरं वरं शुक्लरक्तपीतश्यामं युगानुक्रमेण च शुक्लतेजः स्वरूपं च सत्यस्वरूपिणीं त्रेतायां कुङ्कुमाकारं ज्वलन्तं ब्रह्मतेजसा द्वापरे पीतवर्णं च शोभितं पीतवाससा कृष्णवर्णं कलौ कृष्णं परिपूर्णतमं प्रभुं नवधाराधरोत्कृष्ट श्यामसुन्दरविग्रहं नन्दैकनन्दनं वन्दे
यशोदानन्दनं प्रभुं गोपिकाचेतनहरं राधा प्राणाधिकं परं विनोदमुरलीशब्दं कुर्वन्तं कौतुकेन च रूपेण प्रतिमेनैव रत्नभूषणभूषितं कन्दर्पकोटिसौन्दर्यं बिभ्रतं शान्तमीश्वरं क्रीडन्तं राधया सार्धं वृन्दारण्ये च कुत्रचिन्निर्जनेरण्ये राधावक्षस्थितं जलक्रीडां प्रकुर्वन्तं राधया सह कुत्रचित् राधिका कावरीभारं कुर्वन्तं कुत्रचिद्वने कुत्रचिद्राधिकापादे दन्तवन्तमलन्तकं सदा चर्चिताम्बूलं गृह्णन्तं कुत्रचिन्मुदा पश्यन्तं कुत्रचिदाचिद्राधां पश्यन्ति वक्रचक्षुषा दन्तवन्तं च राधायै कृत्वा मालां च कुत्रचिद्राधया सार्धं गच्छन्तं रासमण्डलं राधा दत्तां गले मालां धृतवन्तं च कुत्रचित् सार्धं गोपालिकाभिश्च विहरन्तं च कुत्रचित् राधां गृहीत्वा गच्छन्तं विहायतां च कुत्रचित् विप्रपत्नी दत्तमन्नं भुक्तवन्तं च कुत्रचित् भुक्तवन्तं तालफलं बालकैः सह कुत्रचित् वस्त्रं गोपालिकानां च हरन्तं कुत्रचिन्मुदा गवां गणं व्याहरन्तं कुत्रचित् बालकैः सह कालीमयमूर्ध्निं पादाब्जं दन्तवन्तं च कुत्रचित् विनोदमुरलीशब्दं कुर्वन्तं कुत्रचिन्मुदा गायन्तं रम्यसङ्गीतं कुत्रचित् बालकैः सह स्तुत्वा सक्रस्तवेन्द्रेण प्रणनाम हरिं भिया पुरा दत्तेन गुरूणां रणे वृत्रासुरेण च कृष्णेन दत्तं कृपया ब्रह्मणे च तपस्यते एकादशाक्षरो मन्त्रः कवचं सर्वलक्षणं दत्तमेतत्त्वकुमाराय पुष्करे ब्रह्मणा पुरा कुमारोऽङ्गिरसे दत्तं गुरुवे गिरसा मुने इदमिन्द्रकृतं स्तोत्रं नित्यं भक्त्या च यः पठेत् स हि प्राप्य दृढां भक्तिमन्ते दास्यं लभेत् ध्रुवं जन्म मृत्युजरा व्याधि शोकेभ्यो मुच्यते नरः न हि पश्यति स्वप्नेऽपि यमदूतं यमालयम् इति श्री ब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे कृष्णस्तोत्रम् इन्द्रकृतं सम्पूर्णम्। ॐ श्रीकृष्णस्तोत्रम् इन्द्र उवाच अक्षरं परमं ब्रह्म ज्योतिरूपं सनातनं गुणातीतं निराकारं स्वेच्छामयमनन्तकं भक्तध्यानाय सेवायै नानारूपधरं वरं शुक्लरक्तपीतश्यामं युगानुक्रमेण च शुक्लतेजः स्वरूपं च सत्यस्वरूपिणीं त्रेतायां कुङ्कुमाकारं ज्वलन्तं ब्रह्मतेजसा द्वापरे पीतवर्णं च शोभितं पीतवाससा कृष्णवर्णं कलौ कृष्णं परिपूर्णतमं प्रभुं नवधाराधरोत्कृष्ट श्यामसुन्दरविग्रहं नन्दैकनन्दनं वन्दे यशोदानन्दनं प्रभुं गोपिकाचेतनहरं राधा प्राणाधिकं परं विनोदमुरलीशब्दं कुर्वन्तं कौतुकेन च रूपेण प्रतिमेनैव रत्नभूषणभूषितं कन्दर्पकोटिसौन्दर्यं बिभ्रतं शान्तमीश्वरं क्रीडन्तं राधया सार्धं वृन्दारण्ये च कुत्रचिन्निर्जनेरण्ये राधावक्षस्थितं जलक्रीडां प्रकुर्वन्तं राधया सह कुत्रचित् राधिका कावरीभारं कुर्वन्तं कुत्रचिद्वने कुत्रचिद्राधिकापादे दन्तवन्तमलन्तकं सदा चर्चिताम्बूलं गृह्णन्तं कुत्रचिन्मुदा पश्यन्तं कुत्रचिदाचिद्राधां
पश्यन्ति वक्रचक्षुषा दन्तवन्तं च राधायै कृत्वा मालां च कुत्रचित् राधया सार्धं गच्छन्तं रासमण्डलं राधा दत्तां गले मालां धृतवन्तं च कुत्रचित् सार्धं गोपालिकाभिश्च विहरन्तं च कुत्रचित् राधां गृहीत्वा गच्छन्तं विहायतां च कुत्रचित् विप्रत्पत्नी दत्तमन्नं भुक्तवन्तं च कुत्रचित् भुक्तवन्तं तालफलं बालकैः सह कुत्रचित् वस्त्रं गोपालिकानां च हरन्तं कुत्रचिन्मुदा गवां गणं व्याहरन्तं कुत्रचित् बालकैः सह कालीमयमूर्ध्निं पादाब्जं दन्तवन्तं च कुत्रचित् विनोदमुरलीशब्दं कुर्वन्तं कुत्रचिन्मुदा गायन्तं रम्यसङ्गीतं कुत्रचित् बालकैः सह स्तुत्वा सक्रस्तवेन्द्रेण प्रणनाम हरिं भिया पुरा दत्तेन गुरूणां रणे वृत्रासुरेण च कृष्णेन दत्तं कृपया ब्रह्मणे च तपस्यते एकादशाक्षरो मन्त्रः कवचं सर्वलक्षणं दत्तमेतत्त्वकुमाराय पुष्करे ब्रह्मणा पुरा कुमारोऽङ्गिरसे दत्तं गुरुवे गिरसा मुने इदमिन्द्रकृतं स्तोत्रं नित्यं भक्त्या च यः पठेत् स हि प्राप्य दृढां भक्ति मन्ते दास्यं लभेत् ध्रुवं जन्म मृत्युजरा व्याधि शोकेभ्यो मुच्यते नरः न हि पश्यति स्वप्नेऽपि यमदूतं यमालयम् इति श्री ब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे कृष्णस्तोत्रम् इन्द्रकृतं सम्पूर्णम्। ॐ श्रीकृष्णस्तोत्रम्। इन्द्र उवाच अक्षरं परमं ब्रह्म ज्योतिरूपं सनातनं गुणातीतं निराकारं स्वेच्छामयमनन्तकं भक्तध्यानाय सेवायै नानारूपधरं वरं शुक्लरक्तपीतश्यामं युगानुक्रमेण च शुक्लतेजः स्वरूपं च सत्यस्वरूपिणीं त्रेतायां कुङ्कुमाकारं ज्वलन्तं ब्रह्मतेजसा द्वापरे पीतवर्णं च शोभितं पीतवाससा कृष्णवर्णं कलौ कृष्णं परिपूर्णतमं प्रभुं नवधाराधरोत्कृष्ट श्यामसुन्दरविग्रहं नन्दैकनन्दनं वन्दे यशोदानन्दनं प्रभुं गोपिकाचेतनहरं राधा प्राणाधिकं परं विनोदमुरलीशब्दं कुर्वन्तं कौतुकेन च रूपेणा प्रतिमेनैव रत्नभूषणभूषितं कन्दर्पकोटिसौन्दर्यं बिभ्रतं शान्तमीश्वरं क्रीडन्तं राधया सार्धं बृन्दारण्ये च कुत्रचिन्निर्जनेरण्ये राधावक्षस्थितं जलक्रीडां प्रकुर्वन्तं राधया सह कुत्रचित् राधिका कावरीभारं कुर्वन्तं कुत्रचिद्वने कुत्रचिद्राधिकापादे दन्तवन्तमलन्तकं सदा चर्चिताम्बूलं गृह्णन्तं कुत्रचिन्मुदा पश्यन्तं कुत्रचिदाचिद्राधां पश्यन्ति वक्रचक्षुषा दन्तवन्तं च राधायै कृत्वा मालां च कुत्रचिद्राधया सार्धं गच्छन्तं रासमण्डलं राधा दत्तां गले मालां धृतवन्तं च कुत्रचित् सार्धं गोपालिकाभिश्च विहरन्तं च कुत्रचित् राधां गृहीत्वा गच्छन्तं विहायतां च कुत्रचित् विप्रत्पत्नी दत्तमन्नं भुक्तवन्तं च कुत्रचित् भुक्तवन्तं तालफलं बालकैः सह कुत्रचित्
वस्त्रं गोपालिकानां च हरन्तं कुत्रचिन्मुदा गवां गणं व्याहरन्तं कुत्रचिद्बालकैः सह कालीमयमूर्ध्निं पादाब्जं दन्तवन्तं च कुत्रचित् विनोदमुरलीशब्दं कुर्वन्तं कुत्रचिन्मुदा गायन्तं रम्यसङ्गीतं कुत्रचिद्बालकैः सह स्तुत्वा शक्रस्तवेन्द्रेण प्रणनाम हरिं भिया पुरा दत्तेन गुरूणां रणे वृत्रासुरेण च कृष्णेन दत्तं कृपया ब्रह्मणे च तपस्यते एकादशाक्षरो मन्त्रः कवचं सर्वलक्षणं दत्तमेतत्त्वकुमाराय पुष्करे ब्रह्मणा पुरा कुमारोऽङ्गिरसे दत्तं गुरुवे गिरसा मुने इदमिन्द्रकृतं स्तोत्रं नित्यं भक्त्या च यः पठेत् स हि प्राप्य दृढां भक्तिमन्ते दास्यं लभेत् ध्रुवं जन्म मृत्युजरा व्याधि शोकेभ्यो मुच्यते नरः न हि पश्यति स्वप्नेऽपि यमदूतं यमालयम् इति श्री ब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे कृष्णस्तोत्रम् इन्द्रकृतं सम्पूर्णम्। ॐ श्रीकृष्णस्तोत्रम् इन्द्र उवाच अक्षरं परमं ब्रह्म ज्योतिरूपं सनातनं गुणातीतं निराकारं स्वेच्छामयमनन्तकं भक्तध्यानाय सेवायै नानारूपधरं वरं शुक्लरक्तपीतश्यामं युगानुक्रमेण च शुक्लतेजः स्वरूपं च सत्यस्वरूपिणीं त्रेतायां कुङ्कुमाकारं ज्वलन्तं ब्रह्मतेजसा द्वापरे पीतवर्णं च शोभितं पीतवाससा कृष्णवर्णं कलौ कृष्णं परिपूर्णतमं प्रभुं नवधाराधरोत्कृष्ट श्यामसुन्दरविग्रहं नन्दैकनन्दनं वन्दे यशोदानन्दनं प्रभुं गोपिकाचेतनहरं राधा प्राणाधिकं परं विनोदमुरलीशब्दं कुर्वन्तं कौतुकेन च रूपेणा प्रतिमेनैव रत्नभूषणभूषितं कन्दर्पकोटिसौन्दर्यं बिभ्रतं शान्तमीश्वरं क्रीडन्तं राधया सार्धं वृन्दारण्ये च कुत्रचिन्निर्जनेरण्ये राधावक्षस्थितं जलक्रीडां प्रकुर्वन्तं राधया सह कुत्रचित् राधिका कावरीभारं कुर्वन्तं कुत्रचिद्वने कुत्रचिद्राधिकापादे दन्तवन्तमलन्तकं सदा चर्चिताम्बूलं गृह्णन्तं कुत्रचिन्मुदा पश्यन्तं कुत्रचिदाचिद्राधां पश्यन्ति वक्रचक्षुषा दन्तवन्तं च राधायै कृत्वा मालां च कुत्रचिद्राधया सार्धं गच्छन्तं रासमण्डलं राधा दत्तां गले मालां धृतवन्तं च कुत्रचित् सार्धं गोपालिकाभिश्च विहरन्तं च कुत्रचित् राधां गृहीत्वा गच्छन्तं विहायतां च कुत्रचित् विप्रपत्नी दत्तमन्नं भुक्तवन्तं च कुत्रचित् भुक्तवन्तं तालफलं बालकैः सह कुत्रचित् वस्त्रं गोपालिकानां च हरन्तं कुत्रचिन्मुदा गवां गणं व्याहरन्तं कुत्रचिद्बालकैः सह कालीमयमूर्ध्निं पादाब्जं दन्तवन्तं च कुत्रचित् विनोदमुरलीशब्दं कुर्वन्तं कुत्रचिन्मुदा गायन्तं रम्यसङ्गीतं कुत्रचिद्बालकैः सह स्तुत्वा शक्रस्तवेन्द्रेण प्रणनाम हरिं भिया पुरा दत्तेन गुरूणां रणे वृत्रासुरेण च कृष्णेन दत्तं कृपया ब्रह्मणे च तपस्यते एकादशाक्षरो मन्त्रः कवचं सर्वलक्षणं दत्तमेतत्त्वकुमाराय पुष्करे ब्रह्मणा पुरा
कुमारोऽङ्गिरसे दत्तं गुरुवे गिरसा मुने इदमिन्द्रकृतं स्तोत्रं नित्यं भक्त्या च यः पठेत् स हि प्राप्य दृढां भक्तिमन्ते दास्यं लभेत् ध्रुवम् जन्म मृत्युजरा व्याधि शोकेभ्यो मुच्यते नरः न हि पश्यति स्वप्नेऽपि यमदूतं यमालयम् इति श्री ब्रह्मवैवर्ते महापुराणे श्री कृष्ण जन्मखंडे कृष्ण स्तोत्रम् इन्द्रकृतं संपूर्णम्। ओम श्री कृष्ण स्तोत्रम्। इंद्र उवाच अक्षरं परमं ब्रह्म ज्योतिरूपं सनातनं गुणातीतं निराकारं स्वेच्छामयमनन्तकं भक्तध्यानाय सेवायै नानारूपधरं वरं शुक्लरक्तपीतश्यामं युगानुक्रमेण च शुक्लतेजः स्वरूपं च सत्ये सत्यस्वरूपिणीं त्रेतायां कुङ्कुमाकारं ज्वलन्तं ब्रह्मतेजसा द्वापरे पीतवर्णं च शोभितं पीतवाससा कृष्णवर्णं कलौ कृष्णं परिपूर्णतमं प्रभुं नवधाराधरोत्कृष्ट श्यामसुन्दरविग्रहं नन्दैकनन्दनं वन्दे यशोदानन्दनं प्रभुं गोपिकाचेतनहरं राधा प्राणाधिकं परं विनोदमुरलीशब्दं कुर्वन्तं कौतुकेन च रूपेण प्रतिमेनैव रत्नभूषणभूषितं कन्दर्पकोटिसौन्दर्यं बिभ्रतं शान्तमीश्वरं क्रीडन्तं राधया सार्धं बृन्दारण्ये च कुत्रचिन्निर्जनेरण्ये राधावक्षस्थितं जलक्रीडां प्रकुर्वन्तं राधया सह कुत्रचित् राधिका कावरीभारं कुर्वन्तं कुत्रचिद्वने कुत्रचिद्राधिकापादे दन्तवन्तमलन्तकं सदा चर्चिताम्बूलं गृह्णन्तं कुत्रचिन्मुदा पश्यन्तं कुत्रचिदाचिद्राधां पश्यन्ति वक्रचक्षुषा दन्तवन्तं च राधायै कृत्वा मालां च कुत्रचिद्राधया सार्धं गच्छन्तं रासमण्डलं राधा दत्तां गले मालां धृतवन्तं च कुत्रचित् सार्धं गोपालिकाभिश्च विहरन्तं च कुत्रचित् राधां गृहीत्वा गच्छन्तं विहायतां च कुत्रचित् विप्रपत्नी दत्तमन्नं भुक्तवन्तं च कुत्रचित् भुक्तवन्तं तालफलं बालकैः सह कुत्रचित् वस्त्रं गोपालिकानां च हरन्तं कुत्रचिन्मुदा गवां गणं व्याहरन्तं कुत्रचिद्बालकैः सह कालीमयमूर्ध्निं पादाब्जं दन्तवन्तं च कुत्रचित् विनोदमुरलीशब्दं कुर्वन्तं कुत्रचिन्मुदा गायन्तं रम्यसङ्गीतं कुत्रचिद्बालकैः सह स्तुत्वा सक्रस्तवेन्द्रेण प्रणनाम हरिं भिया पुरा दत्तेन गुरूणां रणे वृत्रासुरेण च कृष्णेन दत्तं कृपया ब्रह्मणे च तपस्यते एकादशाक्षरो मन्त्रः कवचं सर्वलक्षणं दत्तमेतत्त्वकुमाराय पुष्करे ब्रह्मणा पुरा कुमारोऽङ्गिरसे दत्तं गुरुवे गिरसा मुने इदमिन्द्रकृतं स्तोत्रं नित्यं भक्त्या च यः पठेत् स हि प्राप्य दृढां भक्तिमन्ते दास्यं लभेत् ध्रुवं जन्म मृत्युजरा व्याधि शोकेभ्यो मुच्यते नरः न हि पश्यति स्वप्नेऽपि यमदूतं यमालयम् इति श्री ब्रह्मवैवर्ते महापुराणे श्री कृष्ण जन्मखंडे कृष्ण स्तोत्रम् इन्द्रकृतं संपूर्णम्। ओम श्री कृष्ण स्तोत्रम्। इंद्र उवाच अक्षरं परमं ब्रह्म ज्योतिरूपं सनातनं गुणातीतं निराकारं स्वेच्छामयमनन्तकं भक्तध्यानाय सेवायै नानारूपधरं वरं
शुक्लरक्तपीतश्यामं युगानुक्रमेण च शुक्लतेजः स्वरूपं च सत्ये सत्यस्वरूपिणीं त्रेतायां कुङ्कुमाकारं ज्वलन्तं ब्रह्मतेजसा द्वापरे पीतवर्णं च शोभितं पीतवाससा कृष्णवर्णं कलौ कृष्णं परिपूर्णतमं प्रभुं नवधाराधरोत्कृष्ट श्यामसुन्दरविग्रहं नन्दैकनन्दनं वन्दे यशोदानन्दनं प्रभुं गोपिकाचेतनहरं राधा प्राणाधिकं परं विनोदमुरलीशब्दं कुर्वन्तं कौतुकेन च रूपेणा प्रतिमेनैव रत्नभूषणभूषितं कन्दर्पकोटिसौन्दर्यं बिभ्रतं शान्तमीश्वरं क्रीडन्तं राधया सार्धं वृन्दारण्ये च कुत्रचिन्निर्जनेरण्ये राधावक्षस्थितं जलक्रीडां प्रकुर्वन्तं राधया सह कुत्रचित् राधिका कावरीभारं कुर्वन्तं कुत्रचिद्वने कुत्रचिद्राधिकापादे दन्तवन्तमलन्तकं सदा चर्चिताम्बूलं गृह्णन्तं कुत्रचिन्मुदा पश्यन्तं कुत्रचिदाचिद्राधां पश्यन्ति वक्रचक्षुषा दन्तवन्तं च राधायै कृत्वा मालां च कुत्रचिद्राधया सार्धं गच्छन्तं रासमण्डलं राधा दत्तां गले मालां धृतवन्तं च कुत्रचित् सार्धं गोपालिकाभिश्च विहरन्तं च कुत्रचित् राधां गृहीत्वा गच्छन्तं विहायतां च कुत्रचित् विप्रपत्नी दत्तमन्नं भुक्तवन्तं च कुत्रचित् भुक्तवन्तं तालफलं बालकैः सह कुत्रचित् वस्त्रं गोपालिकानां च हरन्तं कुत्रचिन्मुदा गवां गणं व्याहरन्तं कुत्रचिद्बालकैः सह कालीमयमूर्ध्निं पादाब्जं दन्तवन्तं च कुत्रचित् विनोदमुरलीशब्दं कुर्वन्तं कुत्रचिन्मुदा गायन्तं रम्यसङ्गीतं कुत्रचिद्बालकैः सह स्तुत्वा सक्रस्तवेन्द्रेण प्रणनाम हरिं भिया पुरा दत्तेन गुरूणां रणे वृत्रासुरेण च कृष्णेन दत्तं कृपया ब्रह्मणे च तपस्यते एकादशाक्षरो मन्त्रः कवचं सर्वलक्षणं दत्तमेतत्त्वकुमाराय पुष्करे ब्रह्मणा पुरा कुमारोऽङ्गिरसे दत्तं गुरुवे गिरसा मुने इदमिन्द्रकृतं स्तोत्रं नित्यं भक्त्या च यः पठेत् स हि प्राप्य दृढां भक्तिमन्ते दास्यं लभेत् ध्रुवं जन्म मृत्युजरा व्याधि शोकेभ्यो मुच्यते नरः न हि पश्यति स्वप्नेऽपि यमदूतं यमालयम् इति श्री ब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे कृष्णस्तोत्रम् इन्द्रकृतं सम्पूर्णम्।